पङ्कजहस्ताय सर्वरोगनिवारिणे सर्वरोगनिवारिणे त्रैलोक्यनाथाय दिव्यवैद्याय ते नमः। हे धन्वन्त्री देव करुणा सिन्धो दीनबन्धो उदरशूलपीडितानां दुःखनाशनकारक त्वमेव शरण त्वमेव परमार्थगुरु त्वमेव शरण त्वमेव परमार्थगुरु त्वत्पादपङ्कजे नित्यं मम चित्तं निवसतु। उदरस्य मध्ये ज्वलति यशूलरूपः दाहकः नानाव्याधिभिराक्रान्तं शरीरं क्लेशपीडितम् उदरशूलसंयुक्तं न शक्नोति सुखं स्थितुम् त्वत्स्मरणेन देवेश रोगाः सर्वे नश्यन्ति अत त्वां प्रपद्येऽहं दुःखक्षयकरं प्रभुम्। त्वं हि विष्णो स्वरूपं च जीवनस्य परं बलम् यदा यदा शरीरे पीडा वर्धते दारुणा तदा तदा स्मराम्यहं त्वां वैद्यराजं सनातनम्। त्वन्नाम स्मरणेनैव शान्तिर्भवति निश्चितं भक्तवत्सल देवेश त्राहि मां शरणागतम्। दोषत्रयसमुत्पन्नं शूलं यदि दहत्यन्तः आरोग्यं देहि मे नित्यं सुखं शान्तिं च देहि मे। त्वमेव औषधिरूपेण त्वमेव जीवदाता त्वमेशूलरं देवं धन्वन्ति परमेश्वर त्वामरमजत्माह्यमनत्रे रोगेमशां विश्वम्। आरोग्यबलमायुष्योच्च देमे कराम्यः। ॐ शान्ति शान्ति शान्ति। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वरोगनिवारिणे त्रैलोक्यनाथाय दिव्यवैद्याय ते नमः। हे धन्वन्तरि देव करुणासिन्धो दीनबन्धो उदरशूलपीडितानां दुःखनाशनकारक त्वमेव शरणं नः त्वमेव परमार्थगुरुः त्वत्पादपङ्कजे नित्यं मम चित्तं निवसतु। उदरस्मध्ये ज्वलति यः शूलरूपः दाहकः वायुपित्तकफदोषः सम्भवो दुःखकारकः तं हर त्वं कृपादृष्ट्या शमय रोगमशेषतः भक्तानां हृदयेश्वर त्वमेव शरणं मम। नानाव्याधिभिराक्रान्तं शरीरं क्लेशपीडितम् उदरशूलसंयुक्तं न शक्नोति सुखं स्थितुम् त्वत्स्मरणेन देवेश रोगाः सर्वे विनश्यन्ति अतः त्वां प्रपद्येऽहं दुःखक्षयकरं प्रभु। त्वं हि विष्णो स्वरूपं च जीवनस्य परं बलम् अमृतस्य प्रसूतिः त्वं रोगनाशनकारणम् उदरदुःखविनाशाय दिव्यौषधिप्रदायक मम रोगं हर त्वं
धन्वन्तरि नमोऽस्तु तेस्ते। यदा यदा शरीरे मे पीडा वर्धते दारुणा तदा तदा स्मराम्यहं त्वां वैद्यराजं सनातनम्। त्वन्नामस्मरणेनैव शान्तिर्भवति निश्चितं। भक्तवत्सल देवेश त्राहि मां शरणागतम्।